अनुत्पन्ना अनिरुद्धा अमला न विमला अनूना असंपूर्णा तस्मात् तर्हि शारिपुत्र शून्यतायां न रूपं न वेदना न संज्ञा न संस्कार न विज्ञानम् न चक्षुर्न श्रोत्रं न घ्राणं न जिह्वा न कायो न मनो न रूपं न शब्दो न गन्धो न रसो न स्पर्शव्यं न धर्मः न चक्षुर्धातुर्यावन्न मनो धातुर्न धर्मधातुर्न मनो न विद्या न विद्याक्षयो यावन्न जरामरणं न जरामरणक्षयः न दुःखसमुदय निरोधमार्गः न ज्ञानं न प्राप्तिर्न प्राप्तिः तस्मात् चारिपुत्र अप्राप्तित्वेन बोधिसत्त्वानां प्रज्ञापारमितामाश्रित्य विहरति चित्तावरणः चित्तावरणनास्तित्वात् तत्रस्थो विपर्यासादिक्रान्तो निश्चनिर्वाणः त्र्यतो व्यस्थिताः सर्वबुद्धाः प्रज्ञापारमितामाश्रित्यानुत्तरम् सम्यक् सम्बोधितमपि सम्बुद्धाः तस्मात् ज्ञातव्यः प्रज्ञापारमिता महामन्त्रो महाविद्यामन्त्रो रुद्रमन्त्रो समसममन्त्रः सर्वदुःख प्रशमनमन्त्रः